ॐ श्रौत्रार्हन्ति जनिर्पुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्युगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र उणादिषु प्रथमं पादं पठन्तः स्मः। उणादिप्रकरणस्य प्रथमं पादं पठन्तः स्मः। अस्य प्रथमस्य पादस्य सप्तमः पाठः अस्माकं क्रमे गतपाठः प्रवृत्तः अभूत्। अस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितं पः किच्चा पाने इत्यस्मात् धातोः तुन् प्रत्ययः भवति, स च कित् भवति। पितुः इति रूपं तत्र साधितम्। पितुर्वह्नौ दिवाकरे इत्युक्तं। ततः अर्तेश्चतुः ऋगतौ इति धातोः तुः इति प्रत्ययः भवति। पितुः इति तु तुन्नन्तः साधितः, अत्र तु तु इति नित् न भवति। अतः तत्र ऋतुः स्त्रीपुष्पकालयोः इति साधितं। ततः कमिमनिजनि गाभायाहिभ्यश्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। कम्यादिभ्यः इभ्यः धातुभ्यः तुः प्रत्ययः भवति इति सूत्रस्य अर्थः पठितः। कन्तुः, जन्तुः, गातुः, भातुः, यातुः, हेतुः इत्यादीनि उदाहरणानि तत्र साधितानि। ततः परम् अग्रे सूत्रं पठितं चायः किः इति। तत्र चायरिति धातोः स्थाने कि इति आदेशः भवति। ततः गुणः च भवति केतुः, नाम तु इति प्रत्ययोऽपि भवति, केतुः इति रूपम् उपतः गुणे नैव तत्र धातोः इकारस्य गुणे सति सार्वधातुकार्धातुकयोः इत्यनेन गुणे सति साध्यते। ततः आप्नोतेर्ह्रस्वश्च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र आप्लुव्याप्तु इति धातोः तुः प्रत्ययः भवति, धातोः ह्रस्वश्च भवति इति अप्तुः इति रूपं साधितं। तदनन्तरं तत्र वसेस्तुन् इति सूत्रं पठितं। वसधातोः तुन् इति प्रत्ययः भवति, वस्तु इति रूपं साधितं। ततः अग्रे अगारेणिच्च इति सूत्रान्तरं पठितं। तत्र वसधातोः अगारे अर्थिगमे माने तुन् प्रत्ययः भवति, स च णित् भवति, णित्वात् उपतः वृद्धिः अपि भवति, वृद्धिरपि भवति। वेश्मभूः वास्तुः भवति, अस्त्रियां भवति इति कोशवाक्यम् उद्धृतं। ततः क्रियः कतुः इति अग्रिमं सूत्रम् अस्माभिः पठितं। क्रियकरणे तस्मात् धातोः कतुप्रत्ययः भवति, धातोः गुणः भवति कतुः इत्येतस्य अत्तु इति अवशिष्यते, अतु इति अवशिष्यते, कित् अस्ति सः प्रत्ययः। अतः धातोः गुणः न भवति, यणैव भवति, क्रतुर्यज्ञः इति साधितं। तथा एधि वह्योश्चतुः, अत्र एध अपि च वः इति धातोः चतुः इति प्रत्ययः पठितः। तत्र एधतुः पुरुषः, वहतुः अनड्वान् इति रूपद्वयं साधितं। ततः जीवेरातुः, तत्र जीवातुः अस्त्रियां भक्ते जीविते जीवनौषधे, नाम जीवधातोः आतु प्रत्ययः सति जीवातु इति उदाहरणम् एषु अर्थेषु भवति इति तत्र कोशवाक्यमेव उदाहरणत्वेन प्रदत्तं। ततः आतृकन् वृद्धिश्च इति सूत्रेण जीवधातोः आतृकन् प्रत्यय विधायकं सूत्रं पठितं, धातोः इकः च वृद्धिः पठिता।
जैवात्रिकः तु इन्दु भिषज् भिषग् आयुष्मत्सु कृषीवले एतावत्सु अर्थेषु जैवात्रिक इति शब्दः प्रयुज्यते। ततः कृषिज्यमि तनि धनि सर्जि खर्जिभ्य ऊः इति ऊ प्रत्ययविधायकं सूत्रं पठितं। कृष्यादिभ्यः ऊः इति प्रत्ययः भवति। क्रमशः तत्र कर्षूः, चमूः, तनूः, धनूः, सर्जूः, खर्जूः इत्यादीनि उदाहरणानि दृष्टानि। ततः मृजेर्गुणश्च मृजधातोः ऊ इति प्रत्ययः धातोः तत्र मृजेर्वृद्धिः इति प्राप्तायां तत्र गुणः च एतेन विधीयते। मर्जूः शुद्धीकृत इति तत्र पठितं। तथा वहोधश्च इति अग्रिमं सूत्रम् अस्माभिः पठितम्। अस्य अर्थः नाम वकार वः धातोः ऊ इति प्रत्ययः भवति, हकारस्य च स्थाने धकारादेशः भवति। अतः वधूर्जायास्नुषा त्रिषु येषु अर्थेषु अयं शब्दः भवति इति। ततः कषेष्ठ च इति अग्रिमं सूत्रम् अस्माभिः पठितं। तत्र कषधातोः ऊ प्रत्ययः छान्तादेशश्च भवति। कच्छूः पाम इति साधितं। ततः अग्रिमं सूत्रं पठितं। णित्कसिपद्यर्थेः इति पठितं। नाम कसधातोः पदधातोः ऋधातोः च ऊ प्रत्ययः भवति, तस्य णित्वं च अत्र उच्यते। णित्वकारणात् वृद्ध्यादिकं भवति। कासूः शक्तिः पादूश्चरणधारिणी आरूः पिङ्गलः इमानि उदाहरणानि दृष्टानि। तथा अणोडश्च इति पठितम्। अणधातोः ऊ प्रत्ययः डान्तादेशश्च भवति। आडूर्जलप्लवद्रव्यम् इति पठितम्। ततः अग्रे नै लम्बेर्नलोपश्च इति पठितं। नाम नै उपपदे लम्बधातोः ऊ प्रत्ययः नलोपश्च भवति इति। तुम्ब्यलाबूरुभे समे अलाबू इति रूपं शाकविशेषार्थे अत्र साधितम् अस्माभिः। तदनन्तरं तत्र अग्रिमं सूत्रं पठितं। के श एरञ्चास्या इति। कशब्दे उपपदे षणातेः ऊः स्यात् इत्युक्तम्। एरङ् आदेशः एवं खलु, स च अन्त्यादेशः ङित्वात् भवति श्रुधातोः। कषेरुः तृणकन्दे स्त्री इति च पठितं। बाहुल्कात् उप्रत्यये कषेरुः इति ह्रस्वोकारान्तमपि भवति इत्युक्तं। क्लीबे पुंसि च इत्यस्य लिङ्गव्यवस्था अपि स्मारिता। ततः परं त्रोद्दुट् च इति सूत्रं पठितं। व्याख्यायाम् एतत् सूत्रस्य विचारः पठ्यमानः वर्तते। एतत् सूत्रसम्बद्धः विचारः पठ्यमानः वर्तते। तत्र त्रिप्लवनसन्तरणयोः इति धातोः तत्र ऊ इति प्रत्ययः भवति, किञ्च दुडागमः च भवति। तरतेः ऊः स्यात् दुट् च तर्दूः इति रूपं स्यात् इति रूपम् अस्माभिः पठितं। तर्दूः स्यात् दारुहस्तकः, यस्य हस्ते दारू भवति काष्ठविशेषस्य, काष्ठनिर्मितदण्डविशेषः भवति, सः भवति तर्दूः इति। अत्र सूत्रे व्याख्यायां विचाराः क्रियमाणाः अस्माभिः वर्तन्ते। प्रकृते तत्र गतपाठस्य अन्ते अस्माभिः व्याख्यायाः कः भागः पठितः इति, नाम अन्तिमाः पङ्क्तयः पठामः।
केश एरञ्चास्य श्रुहिंसायामित्यस्य श्र इति पञ्चम्यन्तं शेषं स्पष्टं कषेरुरिति कथम् ऊ प्रत्ययस्यैवानुशासनादित्यतः बाहुलकादिति त्रोदुट् च तृप्लवनसन्तरणयोरित्यस्मात् ऊ प्रत्ययः दुडागमश्च अयं चागमः प्रत्ययस्य एतावत्पर्यन्तं वयं तत्र पठितवन्तः। समीचीनम्। एवञ्च अयम् अस्मत्क्रमे सप्तमः पाठः उणादिप्रकरणे प्रथमस्य पादस्य प्रवृत्तः उणादिप्रकरणस्य प्रथमस्य पाठस्य प्रवृत्तः। अधुना तावत् अस्मत्क्रमे उणादिप्रकरणस्य प्रथमस्य पादस्य अष्टमः पाठः आरब्धः भवति। तत्र व्याख्यातारम् अनुसरामः। नन्वेवं प्रत्ययस्य बलादित्वात् अत्र बलादित्वात् इति कथनीयं वस्तुतः लेखनदोषः जातः अस्ति। अस्तु, बलादित्वात् आर्धधातुकत्वात् इडागमः दुर्वारः इति वाच्यं। क्व तर्दूः इत्यत्र का प्रकृतिः? तत्र तृधातोः प्रत्ययः उ इति विहितः, तस्य दुडागमः कृतः, तृ दू इति जातं खलु, ततः अस्माभिः गुणः कृतः, तर्दूः इति साधितं। तथा चेत् वलादित्वं जातं तर्हि इडागमः स्यात्, तर्हि तरिदूः इति स्यात् रूपम्, एवं खलु। कथयति नेडवशीकृति इति निषेधात्, एवं किल। वस्तुतः अस्यां पङ्क्तौ न चैवम् इति वक्तव्यं, नन्वेवम् इति उक्तवान् खलु, न चैवम् इति वक्तव्यम्, एवं खलु। यतः नेडवशीकृति इत्यनेन तु अत्र प्राप्तस्य इटः निषेधः खलु क्रियते। वशादौ कृति प्रत्यये परतः इडागमः न भवति, तर्हि वशादिः अयं दुडागमानन्तरं भवत्येव खलु। अतः नन्वेवं प्रत्ययस्य बलादित्वात् आर्धधातुकात् इडागमः दुर्वारः इति वाच्यम्। एवं न वक्तव्यं, न चैवम् एवं न वाच्यं, किं बलादित्वं जायते खलु, अतः आर्धधातुकत्वात् आर्धधातुकस्य बलादेः इत्यनेन इडागमः वारयितुं न शक्यते इति न वक्तव्यं। कुतः न वक्तव्यं? नेडवशीकृति इति निषेधात्, एवं खलु। अस्तु, इडागमशङ्काम् उद्भाव्य निवारणं कृतवान्। अग्रे कथयति केचित् त्रोदुक्च इति पठित्वा, सूत्रम् इत्थं पठन्ति केचन। कथयति ऊ प्रत्ययसंनियोगेन प्रकृतेर्दुगागमम् आहुः, नाम प्रकृतेः दुगागमः भवति। सम्यक्। कथयति तेषां यद्यपि इडागमाभावः सिद्धः, नाम प्रकृतेः दुगागमः यदि क्रियेत तर्हि इडागमः सिद्धः इति कथयति। दुगागमे सति तर्हि तृ इति अस्ति खलु, तर्द् इति जायेत, तदा इडागमाभावः तेषां मते सिद्धः इति कथयति। तथापि इगन्तत्वाभावात् अङ्गस्य गुणः न स्यात्। केन? सार्वधातुकार्धधातुकेन। दुग्कृतः तेन इडागमः न भवति इति उच्यते। परन्तु दुकि सति इडागमः किमर्थं न भवेत्? वशादौ कृतिपरतः इडागमः न भवति इत्युच्यते। आर्धधातुकस्य इट् बलादेः इत्युच्यते खलु। तर्हि वस्तुतः प्रकृतेः दुगागमः कृतः चेदपि यदागमन्यायेन इडागमस्य निवृत्तिः तु तथापि न खलु भवति। यतः दुकि सति तर्द् तृद् एतावदेव खलु सिद्ध्यति। यदागमन्यायेन तस्यैव अङ्गभूतः अयं वर्तते। अतः तथापि इगन्तत्वाभावः नैव
नाम तेषां यद्यपि इडागमः सिद्धः इति यदुच्यमानः, इडागमाभावः सिद्धः इति यदुच्यमानं वर्तते, तत्र युक्तिः न भाति। अस्तु, अग्रे गच्छति। तथापि इगन्तत्वाभावात् अङ्गस्य गुणः न स्यात्, तत्तु सत्यम्, अङ्गीकुर्मः। अङ्गस्य गुणः न भवति। तृ इत्यत्र सार्वधातुकार्धातुक इत्यनेन यः गुणः भवति सः न भवति, तदङ्गीक्रियते। अग्रे गच्छति। न च पुगन्तलघुपदस्य च इति गुणो भविष्यति वाच्यम्। तृधातोः ऋकारान्तत्वेन लघुपदत्वाभावात् तत्तु युज्यते। यतः अयं ऋकारान्तः धातुः इति कारणात् कथयति। यदि कथञ्चित् एतन्मते आग्रहः तर्हि दुकञ्च इत्यत्र चकारः दुगागमात् पूर्वं यत् कार्यं भवितव्यं, यत् कार्येण भवितव्यम् इति वक्तव्यं, तदपि भवति इति बोधनार्थम् इति क्लिष्टकल्पनं शरणं। वृथा अस्ति अयं विचारः। वृथा नाम अन्यैः यद् मन्यमानमस्ति तन्न युज्यते, तत् क्लिष्टं, तत्र गौरवं, बहु व्याख्यानं कर्तव्यं भवति। अतः नेड् वशीकृत् इति सामान्यम् अस्ति, सरलम् अस्ति, तेन प्राप्तस्य इडागमस्य अत्र अभावः वक्तव्यः, तावदेव न वा इति एतावान् विचारः अत्र व्याख्यात्रा कृतः अस्ति। भवतु, नाम अस्माकं तु तत्र विचारविस्तरेण बुद्धिवैषद्य लाभः एव भवति। अस्तु, इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रे सूत्रं दृश्यते मूले व्याख्यायां च। दरिद्रातेर्यालोपश्च, एवं खलु। मूले प इति पकाराकारसङ्घातरूपः शब्दः न दृश्यते सूत्रे। मम पुस्तके, भवतां पुस्तके अस्ति चेत् तर्हि तु क्लेशः नास्ति। अतः तत्र प इति योजनीयः, अन्यथा दरिद्रातेर्यालोश्च इति जायेत। दरिद्रातेर्यालोपश्च इति वक्तव्यम्, एवं खलु। सूत्रे दरिद्रादेः इति पञ्चम्यन्तं भवति, यालोपः इति प्रथमान्तं भवति, च इति अव्ययं भवति। तत्र यालोपः इत्यत्र या इत्येतस्य विग्रहं कथयन् अस्ति, नाम कथं विग्रहः अस्ति, मूले स्वयमेव कथयन् अस्ति। इश्च आश्च, व्याख्याता अपि तद्विषये चर्चां करिष्यति अग्रे, अतः व्याख्यातारमेव पठन्तः गच्छामः। सूत्रार्थमादौ कथयन् अस्ति, तदेव कृषिचमित्यादिसूत्रात् ऊः इति अनुवर्तते। नाम यः प्रत्ययः अत्र भवति तस्य अनुवर्तनम् अत्र भवति। ततः तत्र मूले कथयति, नैव व्याख्याता कथयति, दरिद्रा दुर्गतौ इत्यस्मात्, दुर्गतावित्यस्मात् ऊ प्रत्ययः यालोपश्च भवति इत्यर्थः। सम्यक्। तत्र व्याख्यायामपि दुर्गतावित्यस्मात् इत्यत्र दुर्गता क्त्यस्मात्, नाम क्ति इति जातमस्ति, तत् सम्यक् कर्तव्यं, लेखनदोषः। दुर्गतौ इत्यस्मात् इत्येव अस्ति। अस्तु, ऊ प्रत्ययः यालोपश्च भवति इत्यर्थः। यालोप इत्येतद् विवृणोति। इश्च आश्च इति मूले पश्यन्तु। इश्च आश्च यौ, तयोः लोपः, नाम इकारः अत्र आकारश्च अत्र विवक्षितः वर्तते। व्याख्याता कथयति या औ इत्यत्र वृद्धौ यौ, तयोर्लोपः इत्यर्थः। एवं खलु। एवमत्र विग्रहः ज्ञेयः। उदाहरणे स्पष्टीभविष्यति। दर्द्रूः इति अस्माभिः रूपं साधनीयं वर्तते। तर्हि दरिद्रा इति आदित् अस्ति धातुः, सम्यक्। दरिद्रादिर आदित् नास्ति, आकारान्तः अस्ति अयं धातुः खलु। दरिद्रा इति धातोः उ इति प्रत्ययः, तर्हि प्रकृतसूत्रेण तत्र यालोपः भवति, नाम इकारस्यापि लोपः भवति, रेफोत्तरवर्ती यः इकारः अस्ति तस्यापि लोपः भवति,
दर् दा आकारस्यापि लोपः भवति। दर्द ऋ दर्द ऋ दर्दृ किं जायते दर्दृ उ प्रत्ययः दर्द्रू विभक्तिकार्ये कृते दर्द्रूः इति सिद्ध्यति। कोऽर्थः मूले कथयति कुष्ठप्रभेदः नाम शरीरे रोगविशेषः कश्चन वर्तते सः अयं वर्तते इति भावः। सम्यक्। ततः अग्रे अग्रिमं सूत्रमधुना पठामः। मूले व्याख्यायाञ्च सूत्रं दृश्यते नृतिशुद्ध्योः कूः इत्यस्ति। नृतिश्च शिधिश्च नृतिशिधिः तयोः नृतिशुद्ध्योः श्रुति शुद्धधातुः विवक्षितः। षष्ठीविभक्तेः द्विवचनान्तं भवति। कूः इति प्रथमान्तः। व्याख्याता कथयति नृति गात्रविक्षेपे शुद्धहिंसायाम् आभ्यां कू प्रत्ययः स्यात्। कित् भवति अवशिष्यते उ इत्येव। नर्तूर्नर्तकः एवं खलु। नृतधातोः कूः तत्र नर्तुः इति न नृतुः इति तदेव। अन्यथा कित्करणं किमर्थं कित्करणं लघुपदगुणाभावाय एव किल। शुद्धधातुः शुधूरपानम् इति भवति अपानवायुः तस्य कृते उच्यते शुधूः कुप्रत्यये। अत्रापि लघुपदगुणाभावः भवति अतः कु इति कित् अस्ति। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं पठामः सूत्रमधुना। तत्र मूले उच्यते ऋतेरं च व्याख्यायामपि सूत्रं दृश्यते। ऋतेः इति पञ्चमी अपि च गतसूत्रे षष्ठी पञ्चम्यर्थे। प्रकृते तु ऋतेः इति पञ्चमी एव। तत्र अम् इति प्रथमान्तं भवति च इति अव्ययं भवति। तत्र अम् इति आगमः भवति। व्याख्याता कथयति ऋतिः सौत्रः धातुः तस्मात् कू प्रत्ययः स्यात् प्रकृतेः अमागमश्चेत्यर्थः। सम्यक्। मूलेपि उक्तं खलु ऋतिः सौत्रो धातुः ततः कूरमागमश्च। रूपं साधनीयमस्ति रन्तुः। मूले अस्ति खलु रन्तुर्देवनदी सत्यवाक् च। व्याख्याता कथयति ऋतु इत्यत्र नाम ऋतिधातुः अस्ति खलु ष्टिपानिर्दिष्टः ऋत् इति वस्तुतः तकारान्तः। तर्हि ऋत् उ धातोः अमागमः स च अन्त्यात् अचः परतः तिष्ठति ऋ आ त् उ एवं खलु। धातोः गुणः अर् इति गुणः भवति खलु। आम् परन्तु नैव गुणः न भविष्यति यतः कू प्रत्ययः कित् अस्ति खलु अतः यण् एव भवति। ऋ स्थाने यण्। ऋ अं त उ पुनश्च मकारस्य अनुस्वारः न अमः इति आगमस्य अनुस्वारः मकारस्य परसवर्णत्वात् पुनः तकारः लभ्यते। रन्त् ऊरन्तु विभक्तिकार्ये कृते रन्तुः। व्याख्याता कथेन अस्ति ऋतु इति स्थिते अमागमे ऋकारात् परे सति ऋकारस्य यणि च रन्तूरिति रूपम् इति सिद्ध्यति। सम्यक् इति भावः। ततः
उक्तं खलु रन्तोर्देवनदी सत्यवाक् च इति अर्थाः उक्ताः। ततः अग्रिमं सूत्रम् अधुना पठामः। अन्दोद्रम्भुजम्बू इति व्याख्याता इङ्गितं करोति। मूलं पश्यामश्चेत् तत्र सूत्रं वर्तते अन्दोद्रम्भुजम्बूक फेलूककर्कन्धू अम्बूद्रम्भुजम्बूक फेलूकर्कन्धूदिधिषूः इति एते शब्दाः निपात्यमानाः अत्र वर्तन्ते। अन्दूद्रम्भुजम्बू फेलू कर्कन्धू एवं खलु जम्बू अनन्तरं क अपि अस्ति खलु अतः अन्दूद्रम्भुः जम्बूक फेलूक फेलू कर्कन्धू दिधिषूः। पुनः वदामि अन्दूद्रम्भुः जम्बूक फेलू कर्कन्धू दिधिषूः। व्याख्यात मूले कथयति। आम् अपि च प्रकृते विग्रहः कथम् अन्दूश्च जम्बूश्च अन्दूश्च द्रम्भूश्च जम्बूश्च कफेलूश्च जम्बू कफेलू शब्दः विवक्षितः अस्तु। कफेलूश्च कर्कन्धूश्च दिधिषूश्च समाहारद्वन्द्वो भवति पुल्लिङ्गतातो सौत्रत्वात् अस्तु। व्याख्याता कथयति मूले किमुक्तम् एते कुप्रत्ययान्ताः निपात्यन्ते नाम सिद्धाः इमे शब्दाः कुप्रत्ययान्ताः निपात्यन्ते। व्याख्याता कथयति अधिबन्धने द्रिभिः ग्रन्थे ईदित् जनजनने ला आदाने कफपूर्वः कः ला आदाने इति दुधाय धारणपोषणयोः कर्कपूर्वः शो अन्तकर्मणि दिधिपूर्वः येषां समाहारद्वन्द्वात् प्रथमा भवति एवं खलु इति अत्र कश्चन विशेषः। एते कुप्रत्ययान्ताः निपात्यन्ते। अग्रे कथयति अधिधातोरिदित्वान्नुम् द्रिभिधातोरीदित्वात् कथन्नुम् इत्यत्र आह। अस्तु क्रमशः उदाहरणानि पश्यामः। अधि इति धातोः इदित्वान्नुम् भवति अन्द उ अन्दू कोऽर्थः बन्धनम् अधिबन्धने इति धातुः खलु अतः मूले कथयति पश्यन्तु अदूर्बन्धनम् सम्यक्। ततः द्रिभिः ग्रन्थे इत्यस्ति अग्रे द्रिभिः धातोः ईदित्वात् कथन्नुम् इत्यत्र आह निपातनान्नुम् सम्यक्। मूले पश्यन्तु द्रिभिः ग्रन्थे निपातनान्नुम् तर्हि दृम्भ उ दृम्भूः इति साध्यते वा न वा। अपि च केचित् व्याख्याता केचित् दृन्भूरिति पठन्ति। प्रकृते किं पठितं वर्तते दृम्भु आं नकारम् अपि पठन्ति। पूर्वं वार्तिकं पठितमासीत् खलु शब्दाधिकारे तत्र अयं शब्दः आगतः आसीत्। कथयति तन्मते अनुस्वाराभावोऽपि निपातसाध्यः इत्याह। अनुस्वाराभाव इति मूले पश्यन्तु अनुस्वाराभावोऽपि निपातनादित्येके दृन्भूः इति अपरेषां केषाञ्चन मते एवं भवति सम्यक्। ततः अग्रे जम्बूक इति अस्ति खलु जम्बेर्बुक् जम्बूः। व्याख्याता कथयति जनधातोः आह जम्बेर्बुगिति बुगागमे जम्बूक इति नास्ति जम्बूः इति अस्ति। बुगागमोऽपि कुप्रत्ययसंनियोगेन विधीयते इत्यर्थः। ततश्च अनुस्वारे परसवर्णे मकारे जम्बूरिति रूपम् वा न वा। तत्र जनने इति खलु धातुः इति भावः अतः बुगागमः भवति।
कित्वादन्तावयवः जन्बू नकारस्य अनुस्वारः परसवर्णत्वात् मकारः जम्बू विभक्तिकार्ये कृते जम्बूः इति रूपम् इति व्याख्यात्रापि उक्तम्। अग्रे कथयति ननु कथं जम्बूशब्दः उकारान्तः इत्यत्राह बाहुलकादिति मूले पश्यन्तु। जमु अदने इत्यस्येत्येके बाहुलकाध्रस्वोऽपि जम्बुः इति केचन कथयन्ति। सम्यक्। दृन्भूः इति शब्दस्य अर्थचर्चा न मूले कृता न च व्याख्यात्रा कृता। एवं तस्य विविधः अर्थः व्याख्यान्तरे पश्यन्नस्मि। सन्दर्भः इन्द्रवज्रः सूर्यः मृत्युदेवः इत्यादयः। अस्तु। जम्बू इत्येतस्य च अर्थाः तत्र फलविशेषः भवति खलु जम्बूफलम् इति जम्बूद्वीपम् इति क्षेत्रविशेषस्यापि नाम भवति। अस्तु। तर्हि कफन्लाति इति कफलूः इति वा तत्र कफेलूः इति अस्ति मूले तत्र एकारः स्फुटः नास्ति। तत्र व्याख्यात्रा उक्तमासीत् खलु नाम ला आदाने कफपूर्वकः धातुः भवति एवं खलु व्याख्यातः श्लेष्मातकः इति अस्ति। नाम औषधविशेषः अयं भवति। तर्हि प्रकृते निपातनादेत्वं तदेव एकारः कुतः आगतः इति जिज्ञासा जायते खलु। अतः उच्यते निपातनात् अत्र एत्वं सिद्ध्यति। तर्हि कफेलूः इति अस्ति मूले सः शब्दः अस्माभिः व्युत्पादितः। अस्तु। इदानीं धा धातुः मृदहानिधारणपोषणयोः कर्कपूर्वकः इत्युक्तं खलु। कर्कन्धुः इति रूपं साधनीयं वर्तते। तत्र कथयति मूले कर्कन्दधाति कर्कन्दूर्बदरी इत्युच्यते। बद्रविशेषस्य संज्ञा एषा। तर्हि कर्क उपपदे धा धातोः कूप्रत्यये कर्कन्धुः इति निपातनान् नुमपि निपातनात् अत्र साध्यते। अन्यथा धातुः इदित्तु नास्ति यत् प्रकृते नुं स्यात्। एवं किल। ततः अग्रे गच्छति। इदानीम् अन्तिमः शब्दः अस्ति खलु दीधिषु इति तत् सः साधनीयः। मूले गच्छति दिधिं धैर्यं स्यति अर्थात् त्यजति इति दीधिषुः वानव पुनर्भूः इति शोन्तकर्मणि इति भवति अत्र धातुः। अतः दिधि उपपदत्वे दिधि इति शब्दः धैर्यार्थे दिधि उपपदे सो धातोः ऊ प्रत्ययः। तर्हि दीधिः शूः इत्यस्य एव पर्यायशब्दः पुनर्भूः इति उक्तः अस्ति प्रायः। तर्हि विभक्तिकार्ये कृते नाम षत्वं भवति धातोः सकारस्य षत्वं दीधिषूः इति च सिद्ध्यति। सम्यक्। केचित्तु मूले कथयति केचित्तु अन्दू दृम्भू जम्बू कम्बू इति पठन्ति एवं खलु सूत्रे अत्र दम्भ उत्क्लेशे दम्भूः सर्पजातिः एवं रीत्या अन्येषां मते कमेर्बुक् कम्बूः परद्रव्यापहारी कम्बूः परद्रव्यस्य अपहरणं यः करोति सः भवति इति अन्येषां मते अत्र
इति एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रमधुना पठामः। सूत्रं भवति मृग्रोरुतिः इत्यस्ति। तत्र मृग्रोः षष्ठीविभक्तेः द्विवचनान्तं भवति। उतिः इति प्रथमान्तं भवति। तत्र मृच गृच अनयोः इतरेतरयोः द्वन्द्वः भवति। मृग्रौ तयोः मृग्रोः, मृगरौ तयोः मृग्रोः। अस्तु, व्याख्याता कथयति मृङ् प्राणत्यागे गृ निगरणे आभ्याम् उति प्रत्ययः स्यात्। एवं खलु। उतिरिति प्रत्ययो भवति। एवं किल। किम् उदाहरणं? मरुत् इति साध्यते। तर्हि उति इति प्रत्यये इकारः उच्चारणार्थकः। एवं खलु। अतः प्रकृते वस्तुतः प्रकृते इकारः इति संज्ञकः एव ग्राह्यः। किमर्थमिति चेत् यदि इकारम् उच्चारणार्थकं कुर्मः तर्हि मरुत् इत्यत्र अन्ते, एवं खलु, यः तकारः तस्य इति संज्ञा न भवति, वा न वा? यदि इकारम् उच्चारणार्थं स्वीकुर्मः तदा तु अन्त्यः तकारः लभ्येत, तस्य हलन्त्यमित्यनेन इति संज्ञा स्यात्। अतः अत्र इकारः इति संज्ञकः एव मन्तव्यः। सम्यक्। मृ उत् धातोः गुणः लघुपदगुणः सार्वधातुकार्धातुकयोः मर् उत् मरुत् इति रूपं सिद्धं भवति। सम्यक्। ततः गृधातोः गरुत् पक्षः इति पक्षस्य नाम भवति। इदं मरुत् इति तु वायोः अर्थे भवति शब्दः। गृधातोः उति इकारस्य इति संज्ञायां मृ उत् गुणः मरुत् नैव गृ उत् गुणः गर उत् गरुत् इति सिद्ध्यति। व्याख्याता कथयति मरुता मरुतशब्दोऽपि अस्ति, नाम अकारान्तोऽपि अस्ति। तथा च विक्रमादित्यकोशः मरुतः स्पर्शनः प्राणः समीरो मारुतो मरुतु इति एतेन कोऽयं वाति सदाक्षिणात्यमरुतः इति कविराजश्लोके मरुत इति अनुपपन्नम् इति मत्वा दाक्षिणात्यपवनः इति पठन्तः प्रयुक्ताः। गरुत्मान् इत्यत्र मादुपधायाश्च मतोरो यवादिभ्यः इत्यनेन वत्वाभावस्तु अस्य यवादित्वात् सिद्धः। एवं खलु। मादुपधायाश्च मतोर्वो अयवादिभ्यः इति खलु तत्र उच्यते। अयवादिभ्यः इति निषेधात्। समीचीनम्। अस्तु, तर्हि अकारान्तः यः अस्ति मरुत इति शब्दः सः बाहुल्कात् साधनीयः। अस्तु, एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। 95 सूत्रम् अग्रे भवति। मूले व्याख्यायाञ्च पठ्यते। ग्रोमुट्च इति ग्रहः इति पञ्चम्यन्तं भवति। मुट् इति प्रथमान्तं भवति। च इति तु अव्ययपदं भवति। तत्र प्रकृते उतिः नाम मृग्रोरुतिः इत्यतः उतिः इत्यनुवर्तते। सूत्रार्थं कथयति व्याख्याता गृनिगरणे इति धातोः उतिः स्यात् तत्सन्नियोगेन मुडागमश्च। प्रत्ययस्य मुडागमः गर्मुदिति रूपं गर्मुत् सुवर्णं दताविशेषश्च। पश्यन्तु, अतीव विलक्षणं नाम अस्ति खलु सुवर्णस्य।
लताविशेषोऽपि भवति। व्याख्याता कथयति गर्मुतस्त्री सवर्णलतयोः इति कोशादाः स्वर्णं लताविशेषश्चेति। मूले स्वर्णं नास्ति, सुवर्णमस्ति इति उभयोः अर्थः समानः भवितुमर्हति। गर्मुत्सुवर्णं लताविशेषश्च। तर्हि गृ उत् मुडागमः गृ म उत् गुणः सार्वधातुकार्धधातुकयोः गर् म उत् गर्मुत् इति सिद्धि। विभक्तिकार्ये गर्मुत् गर्मुतौ गर्मुतः इत्यादीनि रूपाणि अत्र द्रष्टव्यानि। अग्रिमं सूत्रं पश्यामः। मूले व्याख्यायां च हृषेरुलुच् इति। हृषेः इति पञ्चम्यन्तम्, उलुच् इति प्रथमान्तम्। व्याख्याता कथयति हृष्टौ अस्मात् उलुच् प्रत्ययः स्यात्। हर्षुल इति मूले पश्यन्तु। हर्षुलो मृगकामिनोः। एवं खलु लघुपदगुणः। नाम हृष उल इत्यवस्थायां लघुपदगुणः भवति पोन्दलघुपदस्य च इत्यनेन। हर्ष उल हर्षुल इति सिद्ध्यति प्रयोगः। हर्षुलः मृगकामिनोः। ततः बाहुलकात् चटतेः। व्याख्याता चटुल इति रूपं साधयितुमाह। बाहुलकादिति चटतेरिति मूले उक्तं खलु। बाहुलकात् चटतेः चटे वर्षावर्णयोरित्यस्मात् इत्यर्थः। चटुलं शोभनं, शोभनार्थे चटुल इति शब्दः प्रयुज्यते इति भावः। समीचीनं। ततः अग्रिमं सूत्रमधुना पश्यामः। तत्र मूले व्याख्यायां च सूत्रं प्रदत्तं वर्तते। हृसृरुहि युषिभ्य इति इति। हृसृरुहि युषिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तं भवति। इति इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। सम्यक्। तत्र व्याख्याता कथयति नाम केषां धातूनाम् अत्र इतरेतरयोगद्वन्द्वः वर्तते। हृञहरणे सृगतौ रुहबीजजन्मनि युषि। युषि धातुः पश्यामः। येषां द्वन्द्वात् पञ्चमी। चत्वारः एते अत्र वर्तन्ते धातवः। तत्र युषधातोः अर्थं नोक्तवान् एषः। प्रायः सौत्रः एव धातुः इति भाति। अस्तु, शब्दस्य अर्थं गृहीत्वा कदाचित् सौत्रस्य अस्य धातोः अर्थस्य निर्णयः कर्तुं शक्येत। भवतु। एभ्यः इति प्रत्ययः स्यात्। पश्यन्तु तर्हि इति प्रत्ययोऽपि वर्तते उणादिषु। इकारः तकारस्य इतसंज्ञातः परित्राणार्थः साक्षात् तथैव उति इत्यत्र वर्तते। तद्वत् नाम इकारः तकारस्य इतसंज्ञातः नाम इकारस्य अत्र इतसंज्ञा भवति इति इत्यत्र इत इत्येव अवशिष्यते। यदि उच्चारणार्थकं स्वीकुर्मः तदा तु तस्य नाम तकारः अन्त्यः लभ्येत हलन्त्यमित्यनेन तकारस्य लोपः स्यादिति भावः। समीचीनम्। अग्रे हरिच्छब्दार्थं विवरिषुः विश्वकोशमाह। नाम हरिच्छब्दस्य विवरणस्य चिकीर्षुः अयं ग्रन्थकारः विवरिषुः विश्वकोशं कथयति। हरित् ककुभिः इति मूलविषयः। हरित् ककुभिवर्णे च तृणवाजिविशेषयोः। सम्यक्। हृधातोः इति प्रत्ययः इत अवशिष्यते। गुणः हरित् इति जायते। अर्थः कोशप्रामाण्येन उक्ताः एव। व्याख्याता कथयति हरिद्दिशि स्त्रियां पुंसि हर्षवर्ण
विशेषयोः इति मेदिनीकारः सरिन्नदी इत्यस्ति। व्याख्याता सरिन्नदी इति सुप्रसिद्धं नाम सृधातोः इति प्रत्यये गुणे सर इत सरित इति सिद्ध्यति। रुह धातुः अस्ति अग्रे, रुह बीजजन्मनि। व्याख्याता रोहित शब्दार्थमाह। अस्तु, रुह धातोः इति प्रत्यये लघुवतुगुणे रोहित इति सिद्ध्यति। रोहित मृगविशेषस्य स्त्री। व्याख्याता मृगविशेषस्य स्त्री इति रोहिन् मृग्यान् लताभेदे इति मेदिन्याम्। सम्यक् इति। ततः अग्रे युष इति सौत्रः धातुः तदेव मूले उच्यमानमस्ति बहुत्र। व्याख्याता ननु युषधातुः धातुपाठे नोपलभ्यते इत्यतः युष इति सौत्रधातुः। सम्यक्। तर्हि रूपं किं साधनीयं? योषितिति कथयति। ऋष्यश्च रोहितपुरुषस्य योषितिति भाष्यं। भाष्ये अयं प्रयोगः लभ्यते, नाम स्त्री इत्यस्मिन् अर्थे साध्यते अयं शब्दः। तर्हि युषधातुः इति प्रत्यये तत्र अयं प्रयोगः सिद्ध्यति इति प्रत्यये। युष इति लघुवतुगुणः योषित्। सौत्रः धातुः अत्र वस्तुतः अर्थविशेषः कथयितुं कष्टाय, अथवा कश्चन कल्पयितुमपि शक्यते अर्थः भवतु इति। एतावान् विशेषः अस्मिन् सूत्रे। अग्रिमं सूत्रमधुना पश्यामः। तत्र ताडेरणिलुक्चा इत्यस्ति। ताडेः इति पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनम्। णिलुक् इति प्रथमान्तं च इति अव्ययम्। णेः लुक् णिलुक् षष्ठी समासः। व्याख्याता कथयति तडताडने चुरादिः अस्मात् धातोः इति गतसूत्रात् ऋषिसुरुरुहि युषिभ्यः इति इत्यतः इति इत्यपि अनुवर्तते। अतः कथयति व्याख्याता तडताडने चुरादिः अस्मात् धातोः इति प्रत्ययः स्यात् णिलुक् चेति सूत्रार्थः। ताडयतीति तडित् तडधातोः इति प्रत्ययः इति अवशिष्यते। तडित् स्त्रीलिङ्गे भवति। तडित् तडितौ तडितः इत्यादीनि रूपाणि। एवं खलु। व्याख्याता अत्र कञ्चन विचारम् उपस्थापयति। पश्यामः। कथयति तडिति तडित सौदामनी विद्युत् इत्यमरः। सम्यक्। णेरनिटि इति सूत्रेणैव लोपे सिद्धे अनेन लघुविधानम् उपधावृत्तिभावार्थं। सम्यक् इत्यस्ति। लोपे हि प्रत्ययलक्षणेन उपधावृद्धिर्भवेदेव। पुनः पुनः पठामि। नेरनिटि इति सूत्रेण लोपे सिद्धे अनेन लुग्विधानम्। एवमेव ताडेरनिलुग् जायत। वस्तुतः शुद्धाद्धातोः तत्र इति प्रत्ययः नास्ति। ण्यन्ताद्धातोः इति प्रत्ययः वर्तते। अतः प्रकृते ताडि इत् णेर्लोपः। तर्हि तदेव कथयन्नस्ति। णेर्निटि इति सूत्रेणैव लोपे सिद्धे अनेन लघुविधानम् उपधावृद्धिभावार्थम्। उपधावृद्धिः यथा न स्यात् तदर्थमिति बहवः कथयति। अतएव च भाव्यतः इत्यादौ णिलोपेऽपि वृद्धिर्भवति। सम्यक्। भावी इत्यस्मात् शत्रन्तः प्रयोगः। एवं खलु। परन्तु प्रकृते आम् ताडि इत्यवस्थायाम् उपधावृद्धिर्न भवति।
नैव ताडि इति इत्यवस्थायां णेः लुक् भवति, तर्हि उपधा वृद्धिरपि न सिद्ध्यति। प्रायः निमित्तापाये नैमित्तिकस्याप्यपायः एवं खलु। यतः लुक् विहितः खलु, लुका लुप्यते, अतः प्रकृते तत्र उपधा वृद्धिभावे सति तडिति इत्येव लभ्यते। परन्तु व्याख्यात्रा तत्र उच्यमानं वर्तते णेरिण्डिति सूत्रे लोपे सिद्धे अनेन लोपविधानम् उपधा वृद्धिभावार्थम्। ओह, स्पष्टमेव अस्ति खलु। लोपे हि प्रत्ययलक्षणेन उपधा वृद्धिर्भवत्येव। एवम् अतएव भाव्यतः इत्यादौ णिलोपेऽपि वृद्धिर्भवति। एवम् अधुना स्पष्टं मम पूर्णतया, भवतामपि जातं स्यात् इति चिन्तयामि। अस्तु, ननु ण्यन्तस्य केवलस्य वा तडधातोः ण्यन्तस्य केवलस्य वा तडधातोः सेटकत्वात् इडागमेन एव रूपं सिद्ध्यति। एवं खलु। इडाद्यार्धधातुकत्वेन णेर्लोपाभावेऽपि अनेन लुग्विधानात्। ततश्च तिप्रत्ययः एव विधीयतामिति वाच्यम्। एवं खलु। तिप्रत्ययमात्रविधाने तितुत्रेति इति इणनिषेधप्रसङ्गात्, तस्मात् यथोक्तमेव रमणीयम्। परन्तु अत्र ननु ण्यन्तस्य केवलस्य वा तडधातुसेटकत्वात् सिद्ध्यति इति उक्तवान् खलु अत्र। ततश्च तिप्रत्यय एव विधीयतामिति वाच्यम्। विधीयताम् इति न वाच्यम्। एवं वस्तुतः अत्रापि आरम्भः कर्तव्यः। ननु न च ण्यन्तस्य, एवं यथा सर्वत्र करोति खलु इति एवं रीत्या वस्तुतः व्याख्यात्रा एतस्य आरम्भः कर्तव्यः। ननु न च ण्यन्तस्य केवलस्य वा तडधातोः सेटकत्वात् इडागमेनैव रूपं सिद्ध्यति। इडाद्यार्धधातुकत्वेन णेर्लोपाभावेऽपि अनेन लघुविधानात्। ततश्च तिप्रत्यय एव विधीयतामिति वाच्यम्। तत्र न च इत्यत्र अन्वयः कृतः। इति न च वाच्यं कुतः? तिप्रत्ययमात्रविधाने तितुत्रेति इति इणनिषेधप्रसङ्गात्। एवं खलु। इटः निषेधः प्रवर्त्स्यति, तथा तडिति कथं साधयिष्यति? एवं खलु। तस्माद् यथोक्तमेव रमणीयं। नाम यथा इति प्रत्ययः यथा अत्र उक्तः वर्तते स एव अत्र युज्यते इति भावः। सम्यक् भवतु, समीचीनम्। अग्रिमं सूत्रं पठामः। मूले व्याख्यायाञ्च अग्रे सूत्रं दृश्यते। शमेर्ढः इत्यस्ति। शमेः इति पञ्चम्यन्तं, ढः इति प्रथमान्तं। तत्र शमधातोः ढप्रत्ययः भवति सूत्रस्य अर्थः। व्याख्याता कथयति ननु ढप्रत्यये चुटु इत्यनेन इतसंज्ञा ढकारस्य दुर्वारा, नाम वारयितुं न शक्यते। एवं खलु। किञ्च आयने इति सूत्रेण एयादेशश्च दुर्वारः। किञ्च वलाद्यार्धधातुकत्वात् इडागमश्च दुर्वारः। न च ढप्रत्ययस्य वशादि कृत्वात् नेडवशीकृति इति निषेधः भविष्यति वाच्यं। तस्मिन् सूत्रे नेड् वरमनादाविति परिगणित्वात् क्व भाष्ये। एवञ्च षण्ढ इति रूपम् असाध्वेऽपि शङ्कायामाः बाहुलकादिति मूले पश्यन्तु। बाहुलकात् इति संज्ञा ए आदेशः इट् जनः चुटु इत्यनेन ढकारस्य इति संज्ञा न भवति। किञ्च तस्य आयनेयनीयः इत्यनेन ए आदेशोऽपि न भवति, अपि च प्रकृते इडागमोऽपि न भवति। अतः शं ढ मकारस्य अनुस्वारः परसवर्णत्वेन णकारः लभ्यते। षण्ढः इति सिद्ध्यति। षण्ढः स्यात् पुंसि गोपतौ इति। कोऽर्थः? पुंसि नाम पुंलिङ्गे भवति इति सत्यं। गोपतौ षण्ढः स्यात्। शब्दः तु पुंसि अस्ति। गोपतु नाम गोपतिः, वृषभविशेषः। वस्तुतः षण्ढः इति मूले उक्तं खलु। षण्ढः क्लीबः नपुंसकस्य कृतेपि
प्रयुज्यते अयं शब्दः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। मूले व्याख्यायां च सूत्रमग्रे दृश्यते। कमेरठः। कमेः इति पञ्चम्यन्तम्, अठः इति प्रथमान्तम्। तदेव व्याख्याता कथयति कमुकान्तौ इत्यस्मात् अठप्रत्ययः स्यात्। कमठ इति रूपम्। एवं खलु? कमठः कच्छपे पुंसि भाण्डभेदे नपुंसकं। कच्छपार्थे पुंलिङ्गे भवति, भाण्ड अर्थात् पात्रविशेषार्थे तु नपुंसके भवति इति भावः। खलु? व्याख्याता कथयति जरठशब्दायाः बाहुलकादिति जृ वयोहानु इत्यस्मात् अठप्रत्ययः। जरठः कठिने पाण्डौ कर्कशेऽप्यभिधेयवत् इति मेदिनीकोशे एवं वर्तते। अतः जरठः इत्यपि बाहुलकात् अठप्रत्यये सिद्ध्यति इति भावः। सम्यक्। अग्रे सूत्रं वर्तते रमेर्वृद्धिः। रमेः इति पञ्चम्यन्तं, वृद्धिः इति प्रथमान्तम्, अपि च गतसूत्रात् कमेरठः इत्यतः अठः इति च अनुवर्तते। व्याख्याता कथयति रमुक्रीडायाम् इत्यस्मात् अठप्रत्ययः वृद्धिश्च इत्यर्थः। रामठ इति रूपं मूले उक्तं खलु। रामठं हिङ्गुः। पश्यन्तु कथं नूतनः शब्दाः ज्ञातुं लभ्यन्ते। हिङ्गोः कृते रामठम् इत्यपि उच्यते। विशिष्टः शब्दः। सम्यक्। इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रम् अधुना पठामः। अग्रे सूत्रं वर्तते शमेः खः इति। शमेः इति पञ्चम्यन्तं, ख इति प्रथमान्तं। व्याख्याता कथयति शम उपशमे इत्यस्मात् धातोः ख प्रत्ययः। बाहुलकात् ईनादेशाभावः कस्य ख स्थाने, अतः स ख तथैव तिष्ठति। सम्यक्। अतः शङ्ख मकारस्य अनुस्वारः परसवर्णत्वेन शङ्ख इति लभ्यते विभक्तिकार्ये कृते। शङ्खः। शङ्खो निधौ ललाटस्थ्नि इत्यमरः इत्यस्य पर्यायशब्दाः उक्ताः सन्ति। कोशविवरणपूर्वकं व्याख्यात्र। इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। कणेष्ठः इति। कणेः इति पञ्चम्यन्तं, ठः इति प्रथमान्तं। व्याख्याता कथयति कणनिमीलने इत्यस्मात् ठप्रत्ययो भवति। कण्ठः मकारस्य तत्र कणधातुः खलु निमीलनार्थक। णकारः स्वाभाव्येनैव अस्ति। कण्ठ विभक्तिकार्ये कृते कण्ठः इति प्रयोगः तत्र सिद्धो भवति। ततः अग्रिमं सूत्रम् अधुना पठामः। नैव व्याख्याता किं कथयति कण्ठो गले सन्निधाने ध्वनौ मदनपादपे इति मेदिनीकोशे इत्थं तत्र उक्तं वर्तते। एवं किल। अग्रिमं सूत्रं पठामः। व्याख्याता इङ्गितं करोति कलस्त्रिपश्च। कलस्त्रिपश्च इति वर्तते। तत्र कलः इति प्रथमान्तं, त्रिपः इति पञ्चम्यन्तं, च इति अव्ययं भवति। प्रकृते सूत्रार्थः व्याख्यात्र उच्यते त्रिपप्रीणने इत्यस्मात् धातोः कलप्रत्ययः भवति। एवं खलु? स च कित् इत्यपि स्मर्तव्यम्। अल इति अवशिष्यते। अतः कथयति त्रिपल इति रूपम्। मूलेपि उक्तवान् खलु त्रिपतेः कलप्रत्ययः त्रिपथेः नाम चकारात् त्रिफधातोरपि भवति इति। अतः तत्र एकं रूपं साधितमस्माभिः त्रिपला इति। एवं खलु? तद् त्रिपधातोः कलचि नाम कलप्रत्यये सिद्धम्। अग्रे व्याख्याता कथयति त्रिफले इति रूपं साधयति चादिति। चकारात् त्रिफधातोः समुच्चायकः। चकारः त्रिफधातोः समुच्चायकः इति भावः। तृप्तौ इति अस्ति खलु तौदादिकः सः। अतः तत्र त्रिफलातु फलत्रिके
इत्यस्ति। नाम त्रयाणां फलानां समाहारविशेषः औषधविशेषः भवति। त्रिफला तर्हि त्रिफधातोः कलप्रत्ययः कित्वात् अत्रापि लघुवद्गुणः न भवति। त्रिफल अनन्तलक्षणटाप् उभयत्रापि अवगन्तव्यः। त्रिफला इत्यत्र त्रिफला इत्यत्र सम्यक् एतावान् विशेषः अस्मिन् सूत्रे वर्तते। अग्रिमं सूत्रमादाय अग्रिमपाठे उपस्थिताः भविष्यामः। मङ्गलं श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो स्तूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च उणादिप्रकरणस्यास्य प्रथमपादस्य अष्टम एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।